अथ त्रयोविंशोऽध्यायः। म्लेच्छोद्धारणम्। नामधारक उवाच। साधु साधूदितं क्षेत्रमाहात्म्यं लोकपावनं जगन्निवासो भगवान् यत्रो वासैशलीलया। तत्र तत्राखिला देवा ऋषियोगिमुनीश्वराः निवसन्ति पुनस्तत्र ननु तीर्थानि सर्वशः। कृष्णा पञ्चनदीयोगो धन्योऽन्योऽप्येष तादृशः। स भीमामरजायोगः साक्षात्तु भगवानिह। पशुपक्षिमृगामीनास्तत्रत्याः स्नानपानतः धन्या एव पुनर्नृणां धन्यत्वं किमु वर्ण्यते। यन्माहात्म्यश्रवणतो लीयन्ते पापराशयः किं पुनस्तन्निवसतां सतां वाच्या हि सद्गतिः। भगवद्भक्तियुक्ता ये मुक्तिस्तेषां करे स्थिता मुक्तिं ते परिभाव्यातो भक्तिमेवाश्रयन्त्यरम्। मुक्त्यपेक्षा पुरा भूम्ने सा भवत्कृतबोधतः व्यपेता दूरतो वृद्धा हैतुकी भक्तियोगतः। अतः प्रियतमं विष्णोः कीर्तनश्रवणादिकं तद्गुणश्रवणं श्राव्यं रोचते मे विशेषतः। तस्मात् स्वर्गाय चरितपूरितात्मन् वदस्व मे। श्रीगुरोश्चरितं रम्यं मङ्गलं पावनं परं। कोम्लेच्छसोऽतिहीनोऽपि कृपापात्रं परात्मनः कथं जातो हि भवता यत्तूक्तं म्लेच्छ उद्धृतः। सिद्ध उवाच। धन्योऽसि तेऽद्य भगवत्प्रसादान्मतिरीदृशी अतस्तच्चरितं वक्तुमानन्दोऽतीव वर्धते। यदा स्थितः कुरुपुरे प्रत्यक्षं श्रीपदस्तदा रजकः प्रत्यहं भेजे तं स्तोत्रैर्नतिभिः सदा। कदाचिदाहतं तुष्टः श्रीपादो भाविकोऽसिरे कुर्वकण्टकसाम्राज्यं तच्छ्रुत्वा सोऽतिहर्षितः। सोऽलङ्कृतं नृपं नद्यां क्रीडन्तं युवतीयुतं चतुरङ्गबलोपेतं दृष्ट्वा स्वगतमब्रवीत्। गुरुः कोऽस्य कुतस्त्वीदृग्भाग्यं तज्जीवितं वरं क्व वार्तास्य मयीत्येतज्ज्ञात्वा श्रीपाद आहतं। ज्ञातं ते हृद्गतं त्वत्र जरन्नार्होऽसि जन्मनि राज्यं भोक्तुमतो भुङ्क्ष्व जन्मन्येष्येऽर्पितं ध्रुवं। सम्मतं भवदुक्तं हि यूनो राज्यरसज्ञता राज्येऽप्यस्तु स्मृतिस्तेम इति तं सस्मयाचते। श्रीपादोऽपि तथेत्यूचे प्रेत्यापि रजकस्ततः वैडूर्यनगरे म्लेच्छः सार्वभौमो भवन् नृपः। म्लेच्छधर्मरुचिः पूर्वसंस्काराद्देव विप्रभाक् शुद्धात्मा दानधर्मज्ञः सर्वभूतसमोऽभवत्। तं तत्पुरोहिता ऊचुः स्वधर्मं सेवयोत्तमं मृषोऽद्यवर्णधर्मोऽयमग्राह्यो मनसाप्यसन्। मुखाद्यावयवैर्देहसाम्ये वर्णक्रमः कथम् अचेतनोपलेध्मादौ देवतान्यत्र वा कथम्। राजातानाह धीमान्द्यमिदं सृष्टं परात्मना गुणकर्मभिदा चातुर्वर्ण्यं देवस्तु सर्वगः। स्थूलाक्षराल्लिपिज्ञानं शिशोरिव परात्मनः गुरूक्तार्चाकल्पनया हृत्स्थैर्याद्बोध उद्भवेत्।
सतों वाद्येऽपि बिम्बस्य प्रतीतिर्नमलान्विते तथात्मनो न मलिने प्रतीतिः सा तु निर्मले तत्स्वप्रमाणादिवेदप्रोक्तधर्मपरान् द्विजान् नमस्कुरुत भक्त्या ते देवानामपि देवताः वेदानुसारिस्मृत्युक्तधर्मकर्मानुवर्तिनः पूज्या अतो द्वेषशङ्कां त्यजतेत्याह तान् नृपः ततः कालेन कियता स्फोटकोऽङ्के समुत्थितः तेन राड्व्यथितोऽत्यन्तं मोघाभूत् तत्प्रतिक्रिया राजा यातनया त्यक्तभुक्तिसुप्तिरतिर्द्विजम् आहूय तत्प्रतीकारं पप्रच्छ विनयान्वितः सप्राह नात्र वक्तव्यं भवान् म्लेच्छो द्विजोऽस्म्यहं जनश्रुतिभियैकान्ते वक्तव्यं भूपसत्तमा अथापतुरुभौ पापनाशतीर्थं द्विजोऽब्रवीत् भो पूर्वार्जितदुष्कर्मयोगाद्रोगसमुद्भवः दानभेषजसत्तीर्थदेवसेवादिभिर्भवेत् तच्छान्तिः साधुदृष्ट्यापि सर्वाघहृति दक्षया पुरावन्ती पुरे धर्महीनो भूद्ब्राह्मणब्रुवः त्यक्तकर्मा पिङ्गलाख्यवेश्यासक्तो मदोद्धतः तत्प्राक् पुण्यचयाद्योगी ऋषभः प्राप तत्र तौ सेवयामास तुः प्रेम्णा पादसंवाहनादिभिः स्तुतोर्चितो भोजितोऽनुपर्यङ्के शायितो मले पीततत्पादतीर्थाभ्यां तुष्टः सुष्वापवीजितः सुप्तोऽपि नमितः प्रातरुत्थायागात् स संस्तुतः इयत्पुण्येन तौ प्रेत्य जातौ राजकुले मले वज्रबाहोर्दशार्णेशो महिष्याः कुक्षिमापसः तत्सपत्नी तदा द्वेषाद् गर्भिण्यै गरलं ददौ तेन विद्धापि न मृता दैवात् सा सुषुवे सुतं बालोऽपि विषविद्धो भूदुभौ जातौ व्रणाङ्कितौ तदार्तिर्न शशामापि नानोपायैरुभौ सदा क्रन्दमानौ निराहारनिद्रौ क्षीणौ तु कृच्छ्रतः राजैकदा पूतिगन्धित्रस्तस्तद्वीक्षणात् क्षणात् सूतमाज्ञाप्य सार्भां तां गमयामास कानने घोरेरण्येऽपि तौ त्यक्त्वा राज्ञे सूतस्य शंसतत् ततो रेमेऽन्यभोगिन्या क्रूरो राजातिहृष्टः घोरसत्त्वे वने राज्ञी विजने व्रणकर्षिता अज्ञाताङ्घ्रिगतिस्तन्वी त्रस्ता भूत्कण्टकोपलैः धृतार्भाप्राह हा दैव कष्टमीदृक्प्रदर्शितं सार्भां खादय हिंस्रैर्मां दुःखबन्धाद्विमोचय एवं सा विलपन्ती गाः प्रेक्ष्याग्रे मन्दगामिनी आगत्य प्राह गोपान् भोतृशोत्क्रामन्ति मे सवः तामूचुस्तें विहास्त्यारान् मन्दं श्रुत्यानया व्रज सापि गत्वाम्बुपीत्वोचे सरस्तीरस्थयोषितः कोत्र राजा प्रजा हृष्टा भान्ति मे ब्रूतयोषितः ता ऊचुस्त्वत्र राड्वैश्यः साधु पद्माकरः कृती अत्रान्तरेऽपि तद्दास्यः प्राप्तास्ताभिः सहाययौ राज्ञी विट्पं पुरे दीना सतां पप्रच्छ विस्तरात् सा शशंसादितः सर्वं दयालुस्ताम्ररक्षसः
ततः सुतोऽल्पकालेन व्रणत्रस्तोऽभ्यगान्मृतिं विलपन्ती तदा तन्वी प्रेतमज्ञानतोऽब्रवीत् त्यक्त्वा शोकार्णवेदीनां मातरं मां क्व गच्छसि त्वत्कृतेदो मया भुक्तं कष्टं तन्न स्मरस्यहो त्वदर्थेऽन्तरिता भर्तृपितृमातृहितस्वकाः त्वदर्थं विस्मृतं दुःखं मया राट् त्यक्तयापि मे जीवोऽसि त्वयि यातेऽहं मरिष्ये नात्र संशयः इति तद्रुदितं श्रुत्वा गच्छन् हि ऋषभो मुनिः विट्पतिं प्राप्य तं पृष्ट्वा तां प्राप्योचे कृपार्द्रधीः कुतो रोदिषि राज्ञीदं जगन्मायामयं ह्यसत् भौतिके नश्वरे देहे कुतः पुत्रादिकल्पना कीटः कण्टकधाम्नेव यावदायुर्विचेष्टते जीवः कर्मौघरचितधाम्ना रब्धाशनो वशः कालकर्मगुणोत्पन्नो नायं सम्बन्धलिङ्गभाक् चिदंशः सर्वगो नित्यो देहस्त्वाद्यन्तवानचित् कोऽपि शुग्विषयो नातो धृतिमास्थाय सात्विकीं भज प्रारब्धमश्नन्ति यावदायुः परेश्वरम् एतावदृषभः प्रोक्त्वा विरराम तदा तु सा अबोधविक्लवा प्राह प्रणताश्रुतलोचना भवताध्यात्मतत्त्वं मे प्रोक्तं कारुणिकेन सत् सदा परिचितो बोधस्थेयं नैतेन तन्मयि येन मे सुप्रसन्नं स्यान्मनस्तद्धि विधीयताम् ईशेन प्रेरितो दुःखदशायामपि मे भवान् स तच्छ्रुत्वा सकारुण्यं बालं ज्ञात्वा स्वसेवकं प्रसन्नोऽभूत्स नत्यैव फलन्त्यत्र हि साधवः तप उज्ज्वलितात्मा स साक्षाच्छम्भुरिवापरः चिक्षेपभस्म तद्गात्रे ससुप्तोत्थितवत्स्थितः दत्त्वा सिंशैव कवचं नागायुतबलं मुनिः भूयादजेयो भद्रायुराजशास्तेत्युवाच सः तदा माता सुतोऽपि द्राग्दिव्यगात्रौ बभूवतुः एतावान् साधु महिमा तस्मात् तं शरणं व्रज राजोवाच साधुश्राव्यं त्वया प्रोक्तं सन्माहात्म्यं द्विजोत्तम क्वास्त एतादृशः साधुस्तन्मे कथय भूसुर म्लेच्छोऽयं कथमस्मै तत्कथनीयमिति प्रिय न मन्तव्यं हि दासोऽहं ब्राह्मणानां विशुद्धधीः विप्र उवाच मया तु भीमामरजासङ्गमे कश्चनास्ति सन् साक्षात् परेश्वर इव श्रुतस्तं शरणं व्रज तच्छ्रुत्वा सत्वरं राज्यमेत्य राजा बलान्वितः प्रतस्थे स्वासनारूढः साधु सन्दर्शनाय सः गन्धर्वपुरमासाद्य पौरान् पप्रच्छ कश्चन आस्तेऽत्र तापसस्तं मे भवन्तो दर्शयन्त्वरम् म्लेच्छान् दृष्ट्वापि ते भीता नोचुः क्रुद्धो ब्रवीन्नृपः तद्दर्शनायागतोऽस्मि कुत्रास्ते स तु कथ्यताम् तदोचुः सङ्गमेऽस्तीति तच्छ्रुत्वा सत्वरं नृपः पादचारी नदीं गत्वा ददर्श श्रीगुरुं परं तमपि प्रेक्ष्य भगवान् प्राहरे रजकानुग कुत्र तिष्ठसि कच्चित्त्वं क्षेमी नेहागतः कुतः
तच्छ्रुत्वा श्रीपदं ज्ञात्वा लब्धप्राक्स्मृतिरब्रवीत् त्वद्दत्तराज्यसक्तेन तवाङ्घ्रिविस्मृतौ मया योऽहं प्राग्रजकः सार्वभौमः सोऽभवमीदृशी त्वत्कृपा सत्यसङ्कल्प मम मन्तून् क्षमस्व भोः श्रीपादरजकं कृष्णा विहारे पाहि मानुगम् लोलन्मस्तकबाह्वङ्घ्रिं गलद्धर्षाश्रुमानतं स्फोटकार्तिनिमित्तेन लब्धं ते दर्शनं हरे अन्तर्गतापि संविन्मे लब्धैतर्हि निमेषतः स्फोटकं दर्शय क्वास्त इत्युक्तो गुरुणा सतु सन्तं स्फोटकमप्यङ्केन दृष्ट्वा चकितोऽब्रवीत् स्वामिन्मन्येऽनुगोऽयं ते स्फोटको नयवर्तिनम् आनीय दण्ड्यमन्यत्र कृतकार्यो ययौ खलु तव जाग्रत्सु वाक्येषु दुःखदोषपरिप्लुते असारे सति संसारे मग्नं माज्ञं समुद्धर श्रीगुरुरुवाच तृप्तं तेऽपि मनोभोगैर्भुक्तं राज्यमपीप्सितं लब्धाः पुत्रादयो वापि का वापेक्षास्ति ते वद सप्राह परिपूर्णं मे सर्वं ते कृपयेश्वर त्वद्दत्ताप्यखिला ते श्रीरर्पणीयेत्यपेक्षितं श्रीगुरुरुवाच यतेर्मे गमनं लेच्छगोघ्ने राज्ये कथं भवेत् मां वर्णास्त्वामपि म्लेच्छ हसिष्यन्ति न संशयः राजोवाच रजकोऽहं भवान् श्रीपान्न हिंसातः परं पुरे इत्युक्त्वा लोलदङ्गस्तं नेतुकामोऽस्तु वद्विभुम् सप्राह तुष्ट आयास्ये भक्ताधीनोऽस्मि केवलं हेतुनानेन नोपेक्ष्या मद्भक्ता मद्गतान्तराः स तच्छ्रुत्वोपवेशेषं प्रतीतः स्वासने नृपः वाहान् दत्त्वापि शिष्येभ्यो धृततत्पादुकोऽन्वगात् प्राहाङ्घ्रिचारिणं स्वामी तं तदाराधितो नृप गन्तव्यमस्त्यपीदन्तु न श्लाघ्यं सार्वभौमते सप्राह सार्वभौमः को रजकस्तेऽनुगोऽस्म्यहं त्वयैवन्यस्तभूधूस्त आज्ञयानुचराम्यहम् श्रीगुरुरुवाच दत्तन्ते दिक्पमात्राभिराट्त्वं तेनासि विष्णुवत् राजन्ममाज्ञयैवाश्वमारुह्य व्रजमावद ततः सोऽप्यारुरोहाश्वं तमाह भगवान् नृप गत्यानया क्रियालोपो भवेदग्रे व्रजाम्यतः एहि मन्दं पापनाशतीर्थे तिष्ठामि भूपते इत्युक्त्वार्धक्षणात् पङ्क्तियोजनायतमापतत् स शिष्यः स तु तत्तीर्थे सान्ध्यं कर्माकरोत्तदा सायं देवसुतो नागनाथो गच्छन् ददर्शतं चकोरश्चन्द्रमिव तं दृष्ट्वा हृष्टस्वदैवतं सम्प्रार्थ्य स्वगृहं नीत्वा भोजयामास सादरम् स शिष्यस्तद्गृहे भुक्त्वा तमाहैष्यतिराडिह स तु म्लेच्छो न साध्वेतत्तीर्थे स्थेयमतो द्विज इत्युक्त्वा स ययौ तीर्थं स राजाप्यययौ तदा प्रतीतः पादचारी स निन्ये निजपुरं गुरुम् अलङ्कृतं शुभं नानारत्नतोरणमण्डितं पताकाध्वजसङ्कीर्णं पुरं भास्वत् सुशोभनं गीतवाद्यजयध्वानसङ्कुलं शिष्ययुग्गुरुः
नीराजितो रत्नदीपैः पालकस्थो विवेशसः पट्टकूलच्छन्नसृत्या नीत्वान्तः पुरमीश्वरं भद्रासने तूपवेश्य पूजयामास तं नृपः शिष्यान्यथा स्वपीठस्थान् प्रपूज्य महिषी स्त्रियः पुत्रान् पौत्रान् सखीन् स्वांश्च दर्शयामास शम्भवे गीतं सवाद्यं नृत्यं च छत्रचामरमालिने तस्मै समर्प्य प्रकृतिर्दर्शयामास सर्वशः म्लेच्छाविरुद्धचेष्टं दिक्चक्रुर्भूपं द्विजार्चकं प्रशशंसुर्द्विजा राजा पुण्यश्लोकोऽयमित्यपि गुरुस्तमाह हृष्टोऽस्मि दृष्ट्वा ते प्रकृतिः शुभाः तुष्टोऽस्याभिर्न वा ब्रूहि निःशङ्कं निकटे मम सप्राहाभिर्न तुष्टोऽस्मि साम्राज्यं तेऽङ्घ्रिसंस्थितं श्रुत्वा तत्परमं काङ्क्षे दुरापमपि देहि मे अद्यैव भवते कुर्वे सर्वस्वात्मनिवेदनम् इत्युक्त्वा स तथा चक्रे राट्सङ्कल्पपुरःसरम् श्रीगुरुरुवाच कृतं साधु त्वया भूपतुष्टो नेन ददामि ते मन्मनस्काय भक्ताय शुद्धभावाय काङ्क्षितम् इत्युक्त्वा श्रीगुरुर्यूने भूधुरं पार्थिवार्पितां ज्येष्ठायादाद्विनीताय तदौरससुताय सः भूपं प्राह गुरुः शीघ्रं प्रव्रजाहमितोद्धृतं गत्वा मठं समाश्वास्य शिष्यान् भक्तानपीतरान् श्रीपर्वतं गमिष्यामि त्वमप्येहि नगोत्तमे भवेन्मे दर्शनं तत्र जीवन्मुक्तो भविष्यसि इत्युक्त्वा गौतमीं गत्वा स्नात्वा शिष्यान्वितः प्रभुः सम्प्राप्तो मरजा भीमा सङ्गमं योगिजीवनः तत्रत्या अपि तं दृष्ट्वा सर्वे जह्लादिरे तदा नीराज्य श्रीगुरुं चक्रुस्तदर्थं ब्रह्मभोजनं सर्वत्र प्रसृता भक्तिर्म्लेच्छा अपि भजन्त्यतः कलौ घोरेऽत्र न स्थेयं साक्षादेवेत्यमंस्तसः श्रीशैलमुक्तवद्गत्वा म्लेच्छायापि ससद्गतिं सर्वस्वात्मार्पणाद्दत्त्वा पुनः प्रापाव्ययो मठम् तस्थौ भजत्कामधेनुः प्रत्यक्षस्तत्र वै सताम् अगोचरस्त्वनार्याणां जन्मान्धानामिवोष्णगुः कृष्णापञ्चनदीयोगे प्रातः स्नात्वात्र सङ्गमे कर्म कृत्वान् हि कं भिक्षां मठे भुक्त्वैव तिष्ठति दर्शिता विविधा लीला दर्शयत्यप्यनन्तशः दर्शयिष्यति को वेत्ति प्रभावं तस्य दुर्ग्रहम् यो यो यस्य तु कामस्तद्भजनात् सिद्धिमेत्यरं भजतोऽनुभजत्येष यतोऽसौ भक्तिभावनः जागरूका कलो प्रायः काचिन्न भगवत्कला तत्साक्षाद्भगवन्तं तं श्रद्धया संशयं भज इति सिद्धोदितं श्रुत्वा श्रद्धया संशयं गुरुम् अभ्यर्च्याप्पामृतं द्राक्तच्छ्रवणान्नामधारकः तत्संवादमयं ग्रन्थं धर्म्यं गङ्गाधरात्मजः सच्छ्रीगुरुचरित्राख्यं व्यरचत्तारकं सुधीः यत्र क्वापि स्थापितः प्रेतभूतरक्षो मुख्या सद्ग्रहार्तिघ्न एषः सप्ताहं तत्पाठिने शृण्वतेऽपि दत्तात्रेयोऽभीष्टकामान् ददाति
स एवात्रेयगोत्रोत्थ गणेशब्रह्मपुत्रगां पुनानोऽर्थ्योज्जयत्यत्र ग्रन्थात्मा तारकोऽव्ययः। ॐ नमो भगवन् विश्वहेतो ब्रह्मेडिताजते मालिनो विश्वभृल्लीला विहार्यस्यार्यभावनः। इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते भक्तियोगे म्लेच्छोद्धारणं नाम त्रयोविंशः। अवधूतचिन्तन श्रीगुरुदेवदत्त।